શ્રી સ્વામિનારાયણ ભગવાનની જય. જય સ્વામિનારાયણ, જય અક્ષર પુરુષોત્તમ, અક્ષર પુરુષોત્તમ, જય અક્ષર પુરુષોત્તમ, જય દર્શન સર્વોત્તમ, જય સ્વામિનારાયણ. મુક્ત અનંત સુપૂજિત સુંદર સાકારમ, જય સુંદર સાકારમ, સર્વોપરી કરુણાકર, સર્વોપરી કરુણાકર, માનવ તનુધારમ, જય સ્વામિનારાયણ. પુરુષોત્તમ પરબ્રહ્મ શ્રી હરિ સહજાનંદ, જય શ્રી હરિ સહજાનંદ, અક્ષર બ્રહ્મ અનાદિ, અક્ષર બ્રહ્મ અનાદિ, ગુણાતીતાનંદ, જય સ્વામિનારાયણ. પ્રકટ સદા સર્વકર્તા પરમ મુક્તિદાતા, જય પરમ મુક્તિદાતા, ધર્મ એકાંતિક સ્થાપક, ધર્મ એકાંતિક સ્થાપક, ભક્તિ પરિત્રાતા, જય સ્વામિનારાયણ. દાસ ભાવ દિવ્યતા સહ બ્રહ્મ રૂપે પ્રીતિ, હો બ્રહ્મ રૂપે પ્રીતિ, સુહૃદ ભાવ અલૌકિક, સુહૃદ ભાવ અલૌકિક, સ્થાપિત શુભ રીતિ, જય સ્વામિનારાયણ. ધન્ય ધન્ય મમ જીવન તવ શરણે સુફલમ, હો તવ શરણે સુફલમ, યજ્ઞ પુરુષ પ્રવર્તિત, યજ્ઞ પુરુષ પ્રવર્તિત, સિદ્ધાંતમ સુખદમ, જય સ્વામિનારાયણ. જય સ્વામિનારાયણ, જય અક્ષર પુરુષોત્તમ, અક્ષર પુરુષોત્તમ, જય અક્ષર પુરુષોત્તમ, જય દર્શન સર્વોત્તમ, જય સ્વામિનારાયણ. જય અક્ષર પુરુષોત્તમ, જય સ્વામિનારાયણ. રામકૃષ્ણ ગોવિંદ જય જય ગોવિંદ, રામકૃષ્ણ ગોવિંદ જય જય ગોવિંદ, હરે રામ ગોવિંદ જય જય ગોવિંદ, હરે રામ ગોવિંદ જય જય ગોવિંદ. નારાયણ હરે સ્વામી નારાયણ હરે, નારાયણ હરે સ્વામી નારાયણ હરે, સ્વામી નારાયણ હરે, સ્વામી નારાયણ હરે. કૃષ્ણ દેવ હરે, જય જય કૃષ્ણ દેવ હરે, કૃષ્ણ દેવ હરે, જય જય કૃષ્ણ દેવ હરે, જય જય કૃષ્ણ દેવ હરે, જય જય કૃષ્ણ દેવ હરે. વાસુદેવ હરે, જય જય વાસુદેવ હરે, વાસુદેવ હરે, જય જય વાસુદેવ હરે. जय जय वासुदेव हरे, जय जय वासुदेव हरे। वासुदेव गोविंद जय जय वासुदेव गोविंद, वासुदेव गोविंद जय जय वासुदेव गोविंद, जय जय वासुदेव गोविंद, जय जय वासुदेव गोविंद। राधे गोविंद जय राधे गोविंद, राधे गोविंद जय राधे गोविंद। वृंदावन चंद्र जय राधे गोविंद, वृंदावन चंद्र जय राधे गोविंद। माधव मुकुंद जय माधव मुकुंद, माधव मुकुंद जय माधव मुकुंद। आनंद कंद जय माधव मुकुंद, आनंद कंद जय माधव मुकुंद। स्वामी नारायण स्वामी नारायण, स्वामी नारायण स्वामी नारायण, स्वामी नारायण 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 स्वामी नारायण। अनंत कोटिन्दुरवि प्रकाशे धाम्न्यक्षरे मूर्तिमताक्षरेण सार्धं स्थितं मुक्तगणावृतं च श्रीस्वामिनारायणमानमामि। ब्रह्मादिसम्प्रार्थनया पृथिव्यां जातं समुक्तं च सहाक्षरं च सर्वावतारेष्ववतारिणं त्वां श्रीस्वामिनारायणमानमामि। दुष्प्राप्यमन्ये कठिनैरुपाये समाधिसौख्यं हठयोगमुख्ये निजाश्रितेभ्यो ददतं दयालुं श्रीस्वामिनारायणमानमामि। लोकोत्तरैर्भक्तजनांश्चरित्रै प्रह्लादयन्तं च भुवि भ्रमन्तं यज्ञांश्च तन्वानमपारसत्वं श्रीस्वामिनारायणमानमामि। एकान्तिकं स्थापयितुं धरायां धर्मं प्रकुर्वन्तममूल्यवार्ता वचः सुधाश्च प्रकिरन्तमूर्व्यां श्रीस्वामिनारायणमानमामि। विश्वेशभक्तिं सुकरां विधातुं बृहन्ति रम्याणि महीतलेऽस्मिन् देवालयान्याशु विनिर्मिमाणं श्रीस्वामिनारायणमानमामि। विनाशकं संसृतिबन्धनानां मनुष्यकल्याणकरं महीष्टं प्रवर्तयन्तं भुवि सम्प्रदायं श्रीस्वामिनारायणमानमामि। सदैव सारङ्गपुरस्य रम्ये सुमन्दिरे ह्यक्षरधामतुल्ये सहाक्षरं मुक्तयुतं वसन्तं श्रीस्वामिनारायणमानमामि। निर्विकल्पुक्तम् अति निश्चयतौ घनश्याम महात्मज्ञानयुत भक्ति तौ एकांतिक सुखधाम। मोहि में तौ भक्तपनो तामे कोई प्रकार दोष न रहे कोई जात को सुनियो धर्म कुमार। तुम्हारो तौ हरि भक्त को द्रोह कबो नहीं होय। एकांतिक तव दास को दीजे समागम मोय। नाथ निरंतर दर्श तव तव दासन को दास। एही मांगू करी विनय हरि सदा राखियो पास। हे कृपालु हे भक्तपते भक्तवत्सल सुनो बात। दया सिंधु स्तवन करी मांगू वस्तु सात। सहजानंद महाराज के सब सत्संगी सुजान। ताकू होय दृढ़ वर्तनो शिक्षा पत्री प्रमाण। सौ पत्री में अति बड़े नियम एकादश जोय। ताकी विक्ति करत हूँ सुनियो सब चित प्रोय। हिंसा न करनी जंतु की परत्या संको त्याग। मांस न खावत मद्य को पीवत नहीं बड़ भाग। विधवा कुछ पर शर्त नहीं करत न आत्मघात। चोरी न करनी काहू की कलंक न कोई कुलगात। निंदत नहीं कोई देव को बिन खपतो नहीं खात। विमुख जीव के वदन से कथा सुनी नहीं जात। यही धर्म के नियम में बरतो सब हरिदास। भजो श्री सहजानंद पर छोड़ी और सब आस। रही एकादश नियम में करो श्री हरि पद प्रीत। प्रेमानंद कहे धाम में जाओ निशंक जगजीत। श्री स्वामिनारायण भगवान की जय। अक्षर पुरुषोत्तम महाराज की जय। गुणातीतानंद स्वामी महाराज की जय। भगत जी महाराज की जय। शास्त्री जी महाराज की जय। योगी जी महाराज की जय। प्रमुख स्वामी महाराज की जय। महंत स्वामी महाराज की जय। अंतर्यामी परात्परं हितकरं सर्वोपरि श्री हरि। साकारं परब्रह्म सर्वशरणं कर्ता दया सागरम्। आराध्यं मम इष्टदेव प्रकटं सर्वावतारी प्रभु। वन्दे दुःखहरं सदा सुखकरं श्री स्वामिनारायणम्। साक्षादक्षरधाम दिव्य परमं सेवारतं मूर्तिमान्। सर्वाधार सदा स्वरोम विवरे ब्रह्माण्ड कोटिधरम्। भक्ति ध्यान कथा सदैव करणं ब्रह्मस्थितिदायकम्। वन्दे अक्षर ब्रह्म पादकमलं गुणातीतानन्दनम्। श्रीमन्निर्गुणमूर्ति सुन्दरतनु अध्यात्मवार्तारतम्। देहातीतदशा अखण्ड भजनं शान्तं क्षमासागरम्। आज्ञापालन तत्परं गुणग्रहि निर्दोषमूर्ति स्वयं। वन्दे प्रागजिभक्तपादकमलं ब्रह्मस्वरूपं गुरुम्। शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम्। संस्थास्थापन दिव्यकार्यकरणं सेवामयं जीवनम्। निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम्। शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम्। वाणी अमृतपूर्णहर्षकरणि सञ्जीवनी माधुरी। दिव्यं दृष्टिप्रदान दिव्यहसनं दिव्यं शुभं कीर्तनम्।